सर्वेभ्यो नमो नमः। मित्राणि, क्रियां विना ज्ञानं भारः एव इति वयं श्रुतवन्तः। आगच्छन्तु तादृशमेव सुभाषितं पश्यामः। शास्त्राण्यधीत्यापि भवन्ति मूर्खाः, यस्तु क्रियावान् पुरुषः स विद्वान्। सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम्। अर्थात यथा समीचीनतया विचिन्त्य उक्तस्य औषधस्य नामश्रवण मात्रेण एव कोऽपि रुग्णः स्वस्थः न भवति, तथैव शास्त्राणि अधीतवन्तः जनाः अपि कदाचित् मूर्खाः स्युः। तात्पर्यं यत् स्वीयं ज्ञानम् आचरणे यः आनयेत् सः एव वस्तुतः विद्वान् भवति। अस्तु, नमो नमः।